वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदीवर्गे एतदस्ति 37तमं सत्रम्। पूर्वतने सत्रे वयं शुद्धिकौमुदीपुस्तकस्य 35-100तमं पृष्ठं परिशीलयन्तः आस्म। तत्र प्रथमं वाक्यं समाप्तम् अस्ति। बालः ज्वालाभिः आत्मानं रक्षन् धावितवान् इत्यस्य परिशीलनं कृतमस्ति। ज्वालाभ्यः इति वक्तव्यम् इति निर्णयः श्रावितः अस्ति। ततः अग्रिमं वाक्यम् इदानीं परिशीलयामः। विद्वान् महादेववर्यस्य भाषणम् अस्ति अद्य। एतादृशान् बहून् प्रयोगान् वयं शृणुमः, कुर्मः अपि। कश्चन विद्वान् अस्ति, तस्य विषये अस्माकं महत् गौरवम्। अतः यदा यदा तस्य नाम वदामः पूर्वं विद्वान् इति योजयामः एव। यथा विद्वान् रङ्गनाथशर्मा, विद्वान् सोति नागराजः, विद्वान् महाबलेश्वरभट्टः इत्येवं वयं वदामः। तत्सर्वं शोभनमेव, किन्तु तत्र विद्वान् इति सर्वत्रापि विशेषणम् अस्ति। विशेष्यभूतं पदं यदस्ति अग्रे उच्यते, तस्य का विभक्तिः प्रयुज्यते तद् मनसि निधाय विशेषणस्यापि सा एव विभक्तिः प्रयोक्तव्या। किन्तु तद् विस्मृत्य वयं विद्वान् महादेववर्यस्य भाषणम् अस्ति अद्य इत्येतादृशानि वाक्यानि वदामः। परिशीलयामः तावत्। अत्र विदुषः इति प्रयोक्तव्यम्। अतः शुद्धं वाक्यं भवति विदुषः महादेववर्यस्य भाषणम् अस्ति अद्य। ग्रन्थकारः अग्रे लिखति, महादेववर्यशब्दोत्तरं षष्ठी श्रूयते। महादेववर्यस्य इति षष्ठी श्रूयते। विद्वच्छब्दः तस्य विशेषणं। विशेष्यस्य या विभक्तिः सा एव विभक्तिः स्यात् खलु विशेषणस्यापि। अतः विदुषः इति षष्ठ्यन्तं पदं प्रयोक्तव्यम्। विद्वच्छब्दस्य षष्ठी विभक्तौ एकवचनरूपं भवति विदुषः। अतः विदुषः महादेववर्यस्य भाषणम् अस्ति अद्य इति वाक्यं वक्तव्यम्। एतादृशाः एव अनवधानकृताः प्रयोगाः। अवधानम् अधिकम् अदत्वा कृताः प्रयोगाः, अनवधानकृताः प्रयोगाः केचन यथा। प्रथमं वाक्यमस्ति, श्रीमान् द्विवेदी महोदयेन इदानीं भाषणं क्रियते। द्विवेदी महोदयः भाषणार्थम् अस्माभिः निमन्त्रितः अस्ति। सः आगत्य उपविष्टवान् अपि अस्ति। मञ्चसञ्चालकः वाक्यं वदन् अस्ति, श्रीमान् द्विवेदी महोदयेन इदानीं भाषणं क्रियते। श्रीमान् इति प्रथमाविभक्तिः, द्विवेदी महोदयेन इति तृतीया विभक्तिः अस्ति। अतः प्रथमं
यः श्रीमच्छब्दः उक्तः अस्ति तत्रापि तृतीया विभक्तिः एव वक्तव्या। श्रीमता द्विवेदी महोदयेन इदानीं भाषणं क्रियते इति वक्तव्यम्। अग्रिमं वाक्यं तु अत्यन्तं प्रसिद्धं। स्वामी दयानन्दवर्याः अत्र उपस्थिताः सन्ति। स्वामी दयानन्दवर्याः त्यज्यताम्। स्वामी विवेकानन्दः अत्यन्तं प्रसिद्धः। स्वामी विवेकानन्दः इति कथ्यते चेत् कोऽपि दोषः नास्ति। स्वामी इति पृथक् पदं, विवेकानन्दः इति पृथक् पदम्। उभयत्रापि प्रथमा विभक्तिः अस्ति, स्वामी विवेकानन्दः। स्वामी विवेकानन्दः अत्यन्तं प्रसिद्धः। किन्तु अग्रे कदाचित् विवेकानन्दस्य नाम केन न श्रुतं? तदा अहं वदामि, स्वामी विवेकानन्दस्य नाम केन न श्रुतम्? अथवा समासं कृत्वा अपि कदाचित् स्वामी विवेकानन्दस्य नाम केन न श्रुतम् इति कदाचित् वदेयम्। तत्र स्वामिनः विवेकानन्दस्य इति उभयत्रापि षष्ठीविभक्तेः प्रयोगः करणीयः। अथवा स्वामी शब्दस्य विवेकानन्दशब्दस्य च समासं कृत्वा स्वामी विवेकानन्दस्य इति उच्यते चेत् न दोषः। स्वामी शब्दे प्रातिपदिकं तु स्वामिन्। यदा समासः भवति नकारस्य लोपः भवति, स्वामी विवेकानन्दः इति रूपं भवति। षष्ठीविभक्तौ स्वामी विवेकानन्दस्य, स्वामी विवेकानन्देन तृतीया विभक्तौ, एवं अन्यासु विभक्तिषु प्रयोगः कर्तुं शक्यते। अत्र अस्ति स्वामी दयानन्दवर्याः। अत्रापि मार्गद्वयं। स्वामिनः दयानन्दवर्याः इति पृथक् शब्दद्वयमेव। स्वामिनः दयानन्दवर्याः अत्र उपस्थिताः सन्ति इति वक्तुं शक्नुमः। अथवा स्वामी दयानन्दवर्याः, समस्तं पदं तत्, स्वामी दयानन्दवर्याः अत्र उपस्थिताः सन्ति, एवं उभयथापि वक्तुं शक्यते। किन्तु स्वामी दयानन्दवर्याः इति तु न वक्तव्यमेव। अग्रिमं वाक्यमस्ति, श्रीमती रमावर्यया धन्यवादाः समर्प्यन्ते इदानीम्। रमावर्या अस्ति, अहं तस्याः अपि गौरवं दातुम् इच्छामि। अतः रमा शब्दात् पूर्वं श्रीमती शब्दस्यापि प्रयोगं करोमि, क्रियतां नाम। किन्तु तदा श्रीमती रमावर्यया इति न वक्तव्यम्। रमावर्यया इत्यत्र तृतीया विभक्तिः अस्ति, श्रीमती शब्दे प्रथमा विभक्तिः अस्ति। अतः तत्रापि तृतीया विभक्तेः प्रयोगं कृत्वा श्रीमत्या रमावर्यया धन्यवादाः समर्प्यन्ते इदानीम् इति प्रयोगः करणीयः। अग्रिमं वाक्यमस्ति, चिरञ्जीवी भास्कराय प्रथमं पारितोषिकं दीयते। विद्यालये कोऽपि कार्यक्रमः भवति, बहवः बालाः भागं गृहीतवन्तः भवन्ति। तेषु कश्चन प्रथमं स्थानं प्राप्तवान्, प्रथमं पारितोषिकं तस्मै दातव्यमस्ति। दानसमये उच्यते चिरञ्जीवी भास्कराय प्रथमं पारितोषिकं दीयते। भास्कराय इति
चतुर्थी विभक्त्यन्तं रूपम्। चिरञ्जीवी इति प्रथमा विभक्त्यन्तं रूपम्। विशेषण विशेष्ययोः समान विभक्तिकत्वं नागतम्। भास्कराय इति चतुर्थी विभक्ति अस्ति, चतुर्थी विभक्तेः प्रयोगः अस्ति, तर्हि विशेषणेपि चिरञ्जीवी शब्दस्यापि चतुर्थी विभक्तिः एव भवेत्। तदा चिरञ्जीविने भास्कराय प्रथमं पारितोषिकं दीयते। चिरञ्जीवी, चिरञ्जीविनौ, चिरञ्जीविनः इति रूपाणि भवन्ति। अतः चिरञ्जीविने भास्कराय प्रथमं पारितोषिकं दीयते। अथवा अन्यः मार्गः, समासः क्रियताम्। चिरञ्जीवी भास्कराय, किन्तु तदा वकारस्य अनन्तरम् इकारः ह्रस्वः भवति। चिरञ्जीवी भास्कराय प्रथमं पारितोषिकं दीयते। अन्तिमं वाक्यमस्ति तत्र, विदुषी सहनादेवी वर्यां वेदिकां प्रति निमन्त्रयामि। सहनादेवी वर्या अस्ति, सा विदुषी अस्ति, अतः सर्वदा विदुषी सहनादेवी वर्या इति प्रयोगः क्रियते। इदानीं सहनादेवी वर्यां वेदिकां प्रति आह्वयामि। विशेषणं यदुक्तमस्ति तत्र विदुषी सहनादेवी वर्याम् एवं प्रयोगः न करणीयः। विदुषीं सहनादेवी वर्यां वेदिकां प्रति निमन्त्रयामि। उभयत्रापि द्वितीया विभक्तेः एव प्रयोगः करणीयः। एतेषु वाक्येषु, पूर्वतनेषु वाक्येषु स्थूलाक्षरैः निर्दिष्टानि पदानि परिष्कारम् अर्हन्ति इति भवन्तः जानन्ति एव। कथं परिष्कारः करणीयः इति इदानीं दर्शितमपि अस्ति। एवमेव विद्वान् द्विवेदी महोदया इत्यादयः अपि, विद्वान् द्विवेदी महोदया इति मुद्रितं दृश्यते। कदाचित् महोदयः इति स्यात्, तदा विद्वान् द्विवेदी महोदयः इति भवितुमर्हति। यदि सा स्त्री अस्ति, विदुषी द्विवेदी महोदया इति वक्तव्यम्। एवमेव विद्वान् द्विवेदी महोदया इत्यादयः अपि, प्रायशः बहुवचनमपि स्यात्, द्विवेदी महोदयाः इति ग्रन्थकारस्य आशयः अपि स्यात्। तथा चेत् विद्वांसः द्विवेदी महोदयाः इति उभयत्रापि बहुवचनं प्रयोक्तव्यम्। इत्यादयः अपि तथैव। अग्रिमं वाक्यं, मधुमक्षिकाः छात्रेभ्यः दष्टवत्यः। वृक्षे मधुमक्षिकाः आसन्, छात्राः न जानन्ति स्म, क्रीडितुं वृक्षस्य समीपं गतवन्तः। तदा मधुमक्षिकाः छात्रेभ्यः दष्टवन्तः। अत्रापि छात्रान् दष्टवन्तः इति प्रयोक्तव्यम्। दंशधातुः सकर्मकः, तस्य कर्म अस्ति छात्रपदम् अस्मिन् वाक्ये। कर्मणः द्वितीया कर्तरि प्रयोगे, अतः छात्रान् इति प्रयोगः समुचितः। छात्रेभ्यः इति चतुर्थ्यन्तः प्रयोगः तु प्रादेशिकभाषा प्रभावकारणतः। यथा मदीयायां मातृभाषायां कन्नडभाषायां वयं तु चतुर्थी विभक्तेः एव प्रयोगं कुर्मः अस्मिन् अर्थे।
साक्षात् तस्य शब्दानुवादः क्रियते। अतः मधुमक्षिकाः छात्रेभ्यः दष्टवन्तः इति वयं वदामः, किन्तु तथा न वक्तव्यम्। मधुमक्षिकाः छात्रान् दष्टवत्यः एवं वक्तव्यम्। अस्मिन् पृष्ठे अन्तिमं वाक्यं। ज्येष्ठः सर्वान् बहुमूल्यं मार्गदर्शनं कृतवान्। कार्यक्रमे बहवः कार्यकर्तारः सम्मिलिताः आसन्। मार्गदर्शनं कर्तुं कश्चन ज्येष्ठः निमन्त्रितः आसीत्। सः आगतवान्, मार्गदर्शनं च कृतवान्। अनन्तरम् उच्यते ज्येष्ठः सर्वेषां बहुमूल्यं ज्येष्ठः सर्वान् बहुमूल्यं मार्गदर्शनं कृतवान्। एवं न वक्तव्यं। ज्येष्ठः सर्वेषां मार्गदर्शनं कृतवान्। बहुमूल्यं वदामः। ज्येष्ठः सर्वेषां बहुमूल्यं मार्गदर्शनं कृतवान् इति। अथवा ज्येष्ठः सर्वान् मार्गम् उपदिष्टवान् अथवा उपादिशत् इति वा प्रयोक्तव्यम्। अग्रिमं पृष्ठं 37+100तमं पृष्ठं। मार्गस्य दर्शनं। दर्शनं नाम प्रदर्शनं, मार्गदर्शनं। दर्शनम् इत्यत्र लुट् प्रत्ययः। स च कृत् नाम कृत् प्रत्ययः। कर्तृकर्मणोः कृति इति सूत्रेण कृद्योगे कर्मणः षष्ठी भवति। न लोकाव्यय इति षष्ठी निषेधसूत्रं तु अत्र न प्रवर्तते अवसर अभावात्। कुत्रचित् षष्ठी न भवति इति निषेधरूपेण उच्यते, किन्तु तस्य अत्र प्रसरः न भवति। अतः सर्वशब्दात् षष्ठी एव स्यात्। तस्मात् सर्वेषामिति रूपम्। अतः वाक्यं किं सिद्धम् अभवत् इति चेत् ज्येष्ठः सर्वेषां बहुमूल्यं मार्गदर्शनं कृतवान् इति। अथवा सर्वान् बहुमूल्यं मार्गम् उपदिष्टवान् अथवा उपादिशत् इति प्रयुज्यताम्। तदा सर्वशब्दात् मार्गशब्दाच्च द्वितीया, उभयत्रापि द्वितीया विभक्तिः। उपदिशतेः द्विकर्मकत्वात्। दिशति अस्ति, तत्र उपसर्गयोजेन उपदिशति इति भवति, उपदेशं करोति इत्यर्थे। उपदिशतिः इति यदस्ति तद् द्विकर्मकम्। अतः उभयत्रापि द्वितीया विभक्तेः प्रयोगः क्रियते चेत् न दोषाय। अतः ज्येष्ठः सर्वान् बहुमूल्यं मार्गम् उपदिष्टवान् इति उभयत्रापि द्वितीया विभक्तेः प्रयोगेणापि दोषः परिहृतः भवति। अग्रिमं वाक्यं। सः नाममात्रं कार्यदर्शी अस्ति। काचित् संस्था अस्ति, संस्थायां कानिचित् पदानि सन्ति। कश्चित् अध्यक्षः अस्ति, अन्यः कश्चित् कार्यदर्शी अस्ति। कार्यदर्शी शब्दस्य कः अर्थः? कार्यं दर्शयति, कार्यं पश्यति इति वा कदाचित् कार्यदर्शी भवति। किन्तु यः अस्ति कार्यदर्शी सः किमपि न करोति। तदा तस्य विषये उच्यते सः नाममात्रं कार्यदर्शी अस्ति। कार्यं सर्वमपि अध्यक्षः पश्यति, अन्ये वा पश्यन्ति। नाममात्रेण इति प्रयोक्तव्यम्।
नाममात्रं कार्यदर्शी अस्ति इति न, नाममात्रेण कार्यदर्शी अस्ति इति प्रयोक्तव्यम्। प्रकृत्यादिभ्यः उपसंख्यानम् इति एकं वार्तिकम् अस्ति। तेन वार्तिकेन कर्तृकरणयोः तृतीया इति सूत्रे तृतीया विभक्तिः। कौमुद्याः तत्त्वबोधिनी व्याख्याने एवं लिख्यते, आकृतिगणः अयम् आकृतिगणोऽयम् तेन नाम्ना सुतीक्ष्णः चरितेन दान्तः इत्यादिः सिद्धम् इति। प्रकृत्यादिभ्यः उपसंख्यानम् इति यदस्ति, प्रकृत्यादिगणः एषः आकृतिगणः। आकृतिः गणः नाम तत्सदृशाः अन्येपि शब्दाः तत्र योजयितुं शक्याः। तादृशाः केचन गणाः भवन्ति, ते आकृतिगणाः इति कथ्यन्ते। अतः एव नाम्ना सुतीक्ष्णः चरितेन दान्तः इत्यादि सिद्धम् इति। अवसरेऽस्मिन् अहं कञ्चित् विनोदमपि स्मरामि। मम गुरवः महामहोपाध्यायाः महाबलेश्वरभट्टाः विनोदं कुर्वन्ति स्म। सः अस्ति नाम्ना विश्वासः। इत्युक्ते नाममात्रं तस्य तादृशं, नाम्ना विश्वासः। नाममात्रेण इति यदा आगतं तद्वदेव नाम्ना विश्वासः, विश्वसितुम् अयोग्यः नाम्ना विश्वासः इति वक्तुं शक्यते इति विनोदं कुर्वन्ति स्म। नाम्ना सुतीक्ष्णः इति यदा आगतं तद् स्मृतं मया। चरितेन दान्तः इत्यादि सिद्धम् इति। नाममात्रम् इति प्रथमान्तः प्रयोगः यः कृतः स च अनन्वितः तिष्ठति, तस्य समीचीनः अन्वयः न भवति। अतः तृतीया एव साध्वी। अतः वाक्यं किं सिद्धं? सः नाममात्रेण कार्यदर्शी अस्ति। अग्रिमं वाक्यमस्ति, बालस्य लेशमात्रम् अपि भयं नास्ति। बालः अस्ति, अत्यन्तम् उद्धतः अस्ति सः, कस्माच्चिदपि सः भीतः न भवति। तस्य बालस्य विषये वाक्यं प्रयुज्यते। बालस्य लेशमात्रम् अपि भयं नास्ति। बालस्य भयस्य लेशमात्रम् अपि नास्ति इति प्रयोक्तव्यम्। लेशमात्रं भयं नास्ति इति न, बालस्य भयस्य लेशमात्रम् अपि नास्ति इति प्रयोगः करणीयः। अत्र भयस्य विशेषणत्वेन प्रयुक्तः अस्ति लेशशब्दः। लेशः तु एकदेशवाची, स च षष्ठ्यन्तेन अन्वयं प्राप्नोति, न तु अभेदेन। अतः भयस्य लेशः इति प्रयोगः स्यात्। लेशः कस्य लेशः? भयस्य लेशः। लेशः एव लेशमात्रं, लेशः एव लेशमात्रं। तस्मात् भयस्य लेशमात्रम् अपि नास्ति इति प्रयोगः साधुः। बालस्य भयस्य लेशमात्रम् अपि नास्ति इति शुद्धं वाक्यम्। अग्रिमं वाक्यमस्ति, कश्चन कार्यक्रमः प्रवृत्तः, कार्यक्रमस्य इतिवृत्तम् उच्यते अथवा इतिवृत्तं लिख्यते, तदा एवं वाक्यप्रयोगः क्रियते। रमेशः स्वागतं
सुरेशः धन्यवादांच समर्पितवन्तौ। रमेशः स्वागतं, सुरेशः धन्यवादांच समर्पितवन्तौ। स्वागतं व्याहृतवान्, धन्यवादान् समर्पितवान् इति वक्तव्यम्। नाम पृथगेव क्रियापदद्वयम्। अत्र तु क्तवतु प्रत्ययान्तं रूपं प्रयुक्तमस्ति। पृथक् क्तवतु प्रत्ययान्तरूपद्वयम्। स्वागतं व्याहृतवान्, धन्यवादान् सुरेशः समर्पितवान् इति वक्तव्यम्। वाक्येऽस्मिन् समर्पितवान् इति एकमेव क्रियापदं प्रयुक्तमस्ति। अस्मिन् वाक्ये रमेशः स्वागतं, सुरेशः धन्यवादांच समर्पितवन्तौ इत्यत्र समर्पितवन्तौ इति एकमेव क्रियापदं प्रयुक्तं। तस्मात् सिद्ध्यति यत् रमेशः स्वागतं समर्पितवान्, सुरेशः धन्यवादान् समर्पितवान् इति अर्थात् सिद्ध्यति। वस्तुतः तु स्वागतम् इति वचनविषयः, धन्यवादः च समर्पणविषयः। स्वागतस्य समर्पणं कर्तुं न शक्यते वस्तुतः। अतः स्वागतं व्याहृतं, स्वागतवचनानि उक्तानि इत्यादयः आनुपूर्व्यः प्रयोक्तव्याः। किं करणीयं? रमेशः स्वागतम् उक्तवान् अथवा रमेशः स्वागतवचनानि उक्तवान्। तदनन्तरं सुरेशः धन्यवादान् समर्पितवान्। एवं प्रयोगः उचितः। स्वागतं समर्पितवान् इति तो न प्रशस्ता शैली। नाहं स्वागतं समर्पितवान् इत्येव वदामि इति वदति चेत् ग्रन्थकारः वदति एषा प्रशस्ता शैली न इति वयं वदामः। वयं प्रशस्तां शैलीम् इच्छामः। अतः वयं स्वागतवचनानि उक्तवान्, धन्यवादान् समर्पितवान् इत्येव प्रयोगं कुर्मः। तस्मिन् पृष्ठे अन्तिमं वाक्यं। तस्मिन् उक्ते सति मया कार्यं स्मृतम्। तस्मिन् उक्ते सति मया कार्यं स्मृतम्। तेन उक्ते सति इति प्रयोक्तव्यम्। अग्रिमं पृष्ठं। भावलक्षणसप्तमी सम्बद्धम् उदाहरणम् एतत्। भावलक्षणसप्तमी इत्यस्ति, सती सप्तमी इति, सति सप्तमी इति, सत्सप्तमी इति वा वयं कदाचित् वदामः। तत्सम्बद्धम् उदाहरणमस्ति एतत्। भावलक्षणसप्तमी सम्बद्धम् उदाहरणम् एतत्। क्रियया क्रियान्तरं यत्र लक्ष्यते तत्र क्रियाश्रयपदात् सप्तमी विधीयते, यस्य च भावेन भावलक्षणम् इति सूत्रेण। यस्य च भावेन भावलक्षणम् इति सूत्रम्। उपरितने वाक्ये तस्मिन् उक्ते सति मया कार्यं कृतम् इति वाक्ये कथनं स्मरणं च इति द्वे क्रिये। कथनं स्मरणम् इति। कदा स्मृतम् इति प्रश्ने कृते सति तेन उक्ते सति इति उत्तरं। परिष्कृतं वाक्यं यदस्ति तत्र तेन उक्ते सति मया कार्यं स्मृतम् इत्यत्र तेन उक्ते सति इति उत्तरम्। अत्र कथनं ज्ञातं, तस्य कालः अपि ज्ञातः। तेन उक्ते सति मया कार्यं कृतम् इत्यस्मिन् वाक्ये
कथनं ज्ञातं तस्य कालः अपि ज्ञातः, किन्तु स्मरणं ज्ञातं तस्य कालः न ज्ञातः। अतः कथनक्रियायाः कालः निर्ज्ञातः, स्मरणक्रियायाः कालः अनिर्ज्ञातः। अतः निर्ज्ञातकालकथनक्रिया ज्ञापिका, अनिर्ज्ञातकालस्मरणक्रिया ज्ञाप्या। एका ज्ञापिका क्रिया, एका ज्ञाप्य क्रिया। निर्ज्ञातक्रियायाः निर्ज्ञातक्रियाश्रयः वाक्यादिकं तदत्र न उपात्तं, तेन उक्ते सति इति तावदेव उक्तमस्ति, तेन वाक्ये उक्ते सति इत्यादिकम् अत्र न उक्तमस्ति। निर्ज्ञातक्रियाश्रयः वाक्यादिकं तदत्र न उपात्तं, वाक्यम् इति शब्दस्य प्रयोगः कृतः नास्ति, तेन वाक्ये उक्ते सति इति अध्याहारः करणीयः अस्माभिः, किन्तु तस्य शब्दस्य प्रयोगः कृतः नास्ति। तस्मात् तद्विशेषणात् च सप्तमी, तच्छब्दात् तु तृतीया, कर्तृकरणयोः तृतीया इति सूत्रेण। अतः तस्मिन् उक्ते सति मया कार्यं स्मृतमिति न वक्तव्यं, तेन उक्ते सति मया कार्यं कृतं। तेन वाक्ये उक्ते सति, तेन विषये उक्ते सति, कर्मत्वेन यं शब्दं वदामः तस्यापि सप्तमी विभक्ति भवेत्। तदा तेन उक्ते सति मया कार्यं कृतम् इति वाक्यं भवति। अग्रिमं वाक्यमपि एतत् सम्बद्धमेव अस्ति। स्वामिनी गृहे प्रविष्टवती, चोराः धावितवन्तः। स्वामिनी गृहे प्रविष्टवती, सर्वत्रापि सप्तमी विभक्तिः कृता अस्ति। स्वामिनी गृहं प्रविष्टवती इति प्रयोक्तव्यं, गृहम् इति द्वितीया विभक्तिः। अत्र प्रवेशक्रिया ज्ञापिका अस्ति, तदाश्रयः स्वामी अस्ति। अतः क्रियाश्रयत्वात् स्वामिपदात् तद्विशेषणात् क्तवतु प्रत्ययान्तत्वात् च सप्तमी। स्वामी प्रविष्टवान्, उभयत्रापि सप्तमी विभक्तिः, स्वामिनी प्रविष्टवती इति, यस्य च भावेन इति सूत्रेण। कर्मभूतः गृहशब्दः न क्रियाश्रयः, अतः तस्मात् द्वितीया, कर्मणि द्वितीया इति सूत्रेण। गृहपदात् सप्तमी तु अयुक्ता एव। स्वामिनी गृहं प्रविष्टवती इति वक्तव्यं, गृहे प्रविष्टवती इति न वक्तव्यम्। ज्ञापकक्रियाश्रयः भवितुमर्हन्ति, ज्ञापकक्रियाश्रयाः भवितुमर्हन्ति क्तवत्वन्तेन, क्त्वान्तेन, शत्रन्तेन, तव्यदनीयरन्तेन, शानजन्तेन वा बोध्यमानाः। अतः भावलक्षणसप्तमी प्रयोगे तेषां सर्वविधानामपि उपयोगः भवितुम् अर्हति। क्तवतु प्रत्ययः भवति चेत् गतवान् इति रूपम्, क्ता भवति चेत् पठितः इति रूपम्, क्ता भवति चेत् गतः इति रूपम्, तव्यत् प्रत्ययान्तं गन्तव्यम् इति रूपम्, शत्रुप्रत्यये सति गच्छन् इति रूपम्, अनियर् प्रत्यये सति गमनीयम् इति रूपम्, शानच् प्रत्ययः चेत् वन्दमानः इति रूपम्, शानच् कर्मणि अस्ति चेत् गम्यमानः इति रूपं भवति। अग्रे उदाहरणानि दर्शितानि सन्ति, अतः अग्रिमं पठामि। यदा कर्तृर्थे विहितेन प्रत्ययेन युक्तेन पदेन ज्ञापकक्रियाश्रयः ज्ञाप्यते, तदा कर्तुः तद्विशेषणात् प्रत्ययान्तपदाच्च सप्तमी। कर्तुः अपि भवितुमर्हति,
कर्मणः अपि भवितुम् अर्हति। एवमेव यदा कर्मार्थे विहितेन प्रत्ययेन युक्तेन पदेन ज्ञापकक्रियाश्रयः ज्ञाप्यते तदा कर्मणः तद्विशेषणात् प्रत्ययान्तपदाच्च सप्तमी विभक्तिः। एतान् अंशान् मनसि निधाय वाक्यानि प्रयोक्तव्यानि। अवगमनसाहाय्याय कानिचन अशुद्धानि शुद्धानि च वाक्यानि अधः दत्तानि सन्ति। अशुद्धं वाक्यं भक्तेन देवे वन्दमाने। शुद्धं वाक्यमस्ति भक्ते देवं वन्दमाने सति। अत्र वन्दमाने इत्यत्र कर्तरि शानच् प्रत्ययः अस्ति। अतः भक्ते देवं वन्दमाने सति। भक्ते वन्द्यमाने अशुद्धं भक्तेन वन्द्यमाने इति वक्तव्यम्। वन्द्यमाने इत्युक्तमस्ति मध्ये शब्दः नास्ति, देवशब्दः अध्याहर्तव्यः। भक्तेन देवे वन्द्यमाने सति। बाले पुस्तके पठिते अशुद्धं वाक्यं बालेन पुस्तके पठिते सति अर्थः ज्ञातः किमपि वक्तव्यम्। शिशौ स्वप्ने दृश्यमाने अशुद्धं शिशुना स्वप्ने दृश्यमाने सति माता गत्वा उत्थापितवती किमपि वाक्यम्। अग्रे बाले स्नानं क्रियमाणे। क्रियमाणे शानच् प्रत्ययः अस्ति, किन्तु अत्र तु कर्मणि शानच् प्रत्ययः अस्ति। बालेन स्नाने क्रियमाणे सति इति वक्तव्यम्। रामे सीता दृष्टे। अत्र सीता अस्ति, दृष्टे इति न भवति। सीतायां दृष्टायां पुनः रामेण इति तृतीया विभक्ति अपि प्रयुक्तव्या। रामेण सीतायां दृष्टायाम् इति वक्तव्यम्। रामे सीतां दृष्टवती इति वक्तुं शक्यते। रामे दृष्टवती उभयत्रापि सप्तमी वक्तुं शक्यते एव। रामे सीतां दृष्टवती। अग्रे किमपि अस्ति रामेण सीतायां दृष्टायां कर्मणि उभयतापि भवितुम् अर्हति। आहत्य भावलक्षणसप्तमी या अस्ति तस्याः विषये किञ्चित् जागरूकता वोढव्या। अग्रिमं वाक्यमस्ति सम्मेलनं कथं भवितव्यम् इति सम्यक् चिन्त्यताम्। भवितव्यशब्दः पूर्वमपि आगतः अस्ति। सम्मेलनेन इति प्रयोगः स्यात्। भवितव्यम् इत्यत्र भावे तव्यत्, अतः यतः भूधातुः अकर्मकः, तस्मात् एतस्मिन् वाक्ये सम्मेलनशब्दात् प्रथमा भवितुं न अर्हति। क्रियया अनुक्तत्वात् कर्तृकर्मणोः तृतीया इति सूत्रेण तृतीया एव। प्रादेशिकभाषासु या आनुपूर्वी दृश्यते सा संस्कृते क्वचित् न संगच्छते इत्येतत् सदा अस्माभिः स्मर्तव्यम्। अग्रिमं वाक्यं गोलिकाः प्रहृत्य सैनिकेन 10 जनाः मारिताः। गोलिकाभिः प्रहृत्य इति वा गोलिकाः प्रयुज्य इति वा वक्तव्यम्। यदा प्रहरणक्रिया भवति तदा गोलिकानां करणत्वं स्यात्। अतः गोलिकाभिः प्रहृत्य इति वाक्यविन्यासः करणीयः। गोलिकाः इत्यस्यैव यदि कर्मत्वम् इष्यते तदा धात्वन्तरम्
प्रयुज्य इत्यादयः धात्वन्तरं प्रयोक्तव्यम्। अतः गोलिकाभिः प्रहृत्य इति वक्तव्यम् अथवा गोलिकाः प्रयुज्य इति वा वक्तव्यम्। गोलिकाः प्रहृत्य इति वाक्यविन्यासः अस्ति चेत् सैनिकः गोलिकाः एव प्रहरति इत्यस्य अर्थस्य प्रतीतिः भवति। शत्रुः पुरतः अस्ति, सः सैनिकः शत्रुं न प्रहरति, किन्तु गोलिकाः याः सन्ति ताः गोलिकाः एव प्रहरति इत्यर्थः सिद्धः भवति। सैनिकः तु शत्रून् प्रहर्तुम् इच्छति, तस्यां शत्रुप्रहरणक्रियायां गोलिकानां करणत्वमेव युज्यते। अतः गोलिकाभिः प्रहृत्य इति वाक्यविन्यासः औचित्यम् आवहति। अग्रिमं वाक्यं भीमसमानाः केऽपि न सन्ति। महाभारतस्य भीमः अत्यन्तं बलवान् इति प्रसिद्धः, तत्सदृशाः अन्ये के सन्ति? अतः भीमसमानाः केऽपि न सन्ति। कोऽपि नास्ति इति एकवचनप्रयोगः समुचितः। केऽपि न सन्ति इत्यत्र सत्तायाः बहुत्वं निषिध्यते। बहुत्वस्य निषेधेन द्वित्वस्य एकत्वस्य वा निषेधः भवेत् एव इति नास्ति। अर्थतः क्वचित् कोऽपि नास्ति इति बोधः कैश्चित् प्राप्येत। वक्ता तु एकोऽपि नास्ति इत्येव वक्तुम् इच्छति। भीमसदृशः अन्यः एकः जनः अपि नास्ति इति वक्तुम् इच्छति। अतः कोऽपि नास्ति इत्यस्याः आनुपूर्व्याः एव आश्रयणं वरम्। अस्मिन् अध्याये अन्तिमं वाक्यम् एतदस्ति। माता बालाय वस्त्रं धारयति। स्वयं धर्तुं न शक्नोति बालः, तदा माता किं करोति? वस्त्रं धारयति। माता बालाय वस्त्रं धारयति। बालेन इति प्रयोक्तव्यम्। माता बालेन वस्त्रं धारयति। बालाय इत्यत्र चतुर्थी अस्थाने। बालः वस्त्रं धरति इत्येतत् अन्यन्तं वाक्यम्, अणिजन्तं तादृशं वाक्यमस्ति। अत्र बालः कर्ता, बालः वस्त्रं धरति इत्यत्र। ण्यन्तावस्थायां सः भवति प्रयोज्यकर्ता। गतिबुद्धिप्रत्यवसानार्थ शब्दकर्मा कर्मकाणाम् अणिकर्ता सणौ इति सूत्रमेदस्ति। तत्र इत्यादिभिः सूत्रैः धृधातुयोगे कर्मसंज्ञा तु न विहिता। अतः प्रयोज्यकर्तुः तृतीया एव साध्वी। माता बालेन वस्त्रं धारयति। कर्तृद्वयं भवति। मातापि कर्त्री, बालः अपि कर्ता अस्ति। माता इति तु प्रयोजककर्ता, प्रयोजककर्त्री माता। बालः अस्ति प्रयोज्यकर्ता भवति। तस्य तु तृतीया विभक्तिः भवति। तदा तु माता बालेन वस्त्रं धारयति इति वाक्यस्य प्रयोगः भवति। एवं शुद्धिकौमुदी ग्रन्थे पंचमः अध्यायः समाप्तः। अग्रिमे सत्रे षष्ठस्य अध्यायस्य आरम्भं करिष्यामः। नमो नमः।